योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं समाराधकाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन च अद्य पुनरेकवारमाश्विनमासे शुक्लपक्षे चतुर्थ्यां सौम्यवासरे एतदनुसारम् अक्टोबर् मासस्य 18 दिनाङ्के त्रयोविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवद्विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं सद्ग्रन्थं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। ब्रह्मणः स्वरूपं कीदृशं तस्मिन् विषये यत्र चर्चा चलति विविधानि विशेषणानि प्रदत्तानि सन्ति। यैः विशेषणैः विशेष्यं कीदृशमस्ति तद्ज्ञातुं शक्यते। तादृशः एकः आयासः अस्माभिः मिलित्वा क्रियते। अतः परं ब्रह्म सदद्वितीयं विशुद्धविज्ञानघनं निरञ्जनं प्रशान्तमाद्यन्तविहीनमक्रियं निरन्तरानन्दरसस्वरूपम् निरस्तमायाकृतसर्वभेदं नित्यं सुखं निष्कलमप्रमेयम् अरूपमव्यक्तमनाख्यमव्ययं ज्योतिस्वयं किञ्चिदिदं चकास्ति। एवं प्रकारेण द्वयोः श्लोकयोः ब्रह्मणः विशेषणानि प्रदत्तानि सन्ति। अत्र क्रमेण अस्माभिः यानि विशेषणानि विलोकितानि तानि सन्ति। परं ब्रह्म कीदृशम् अस्ति तर्हि परं सत् अद्वितीयं विशुद्धं विज्ञानघनं निरञ्जनं प्रशान्तम् आद्यन्तहीनं वा आद्यन्तविहीनम् अक्रियं निरन्तरानन्दरसस्वरूपं निरस्तमायाकृतसर्वभेदं नित्यम्। एतानि विशेषणानि अस्माभिः विलोकितानि। यानि विशेषणानि सन्ति 12 विशेषणानि जातानि। नित्यमस्ति, देशकालपरिच्छिन्नमस्ति, एवं च अविभक्तम् अस्ति, अखण्डितम् अस्ति, अमर्यादितम् अस्ति, असीमितम् अस्ति, अभेद्यम् अस्ति। एतादृशम् इदं सर्वसामर्थ्ययुक्तम् इदं ब्रह्मतत्त्वम् अस्ति। ततः अग्रे एकं विशेषणं दत्तमस्ति सुखम्। सुखशब्दस्य बहवः अर्थाः भवन्ति।
अत्र सुखशब्दस्य कः अर्थः? तर्हि ब्रह्मणः अनुभूतेः यः आनन्दः अस्ति तम् आनन्दं प्रतिपादयितुं यत्र अवसरः अस्ति तत् सुखमस्ति। आनन्दः अस्ति किन्तु आनन्दस्य प्रतिपादने अवसरः नास्ति चेत् पुनः तत् सुखं नास्ति। भगवान् आनन्दस्वरूपः अस्ति किन्तु तस्य आनन्दः प्रकटितः अपि भवति, तस्य आनन्दस्य स्पर्शः अपि भवति, तस्य आनन्दस्य अनुभूतिरपि कारयति सः। तद्वत् यदि अस्माकं स्थितिः आनन्दात्मिका अस्ति, तस्याः आनन्दात्मिकायाः स्थितेः यदि स्पर्शः न भवति, अनुभूतिः न भवति, संक्रमणं न भवति चेत् पुनः तद् दुःखम्। यथा उदाहरणरूपेण एकः मूकः जनः अस्ति, मूकः जनः यः वक्तुं न जानाति वा वक्तुं शक्तिः नास्ति, तादृशः मूकः जनः अस्ति। तस्मै मूकाय मिष्टान्नं बहु रोचते, मिष्टान्नं बहु रोचते। अतः तस्य मुखे मिष्टान्नं स्थापयामः, कारणं सः मिष्टान्नम् इच्छति, मधुरपदार्थम् इच्छति। अतः अस्माकं दायित्वम् अस्ति, यदि सः मिष्टान्नम् इच्छति चेत् अस्माभिः मिष्टान्नम् आनीय तस्य मुखे स्थापितम्। पश्चात् यदि अस्माभिः पृच्छा क्रियते वा न क्रियते, किन्तु मिष्टान्नं भुक्त्वा तेन मूकेन यः आनन्दः प्रतिपादितः, आनन्दः अनुभूतः, किन्तु तस्य आनन्दस्य या अनुभूति विहिता, ताम् अनुभूतिं प्रतिपादयितुं पुनः तस्य शब्दाः न सन्ति। इदम् एकं दुःखम् अस्ति। आनन्दस्तु अनुभूतः, किन्तु यथा द्वितीयम् श्रीमद्भागवत महापुराणे दशमस्कन्धे रासलीलायाः एकं सुखम् अस्ति, एकः आनन्दः अस्ति। तर्हि याभिः गोपिभिः रासलीलायाः आनन्दः सम्प्राप्तः, स च आनन्दः कीदृशः आसीत् इति गृहमागत्य पुनः वर्णयितुं प्रतिपादयितुं शब्दाः न सन्ति, भावाः न सन्ति, अभिव्यक्तिः नास्ति, अनुभूति प्रतिपादने दक्षता नास्ति, सामर्थ्यं नास्ति चेत् पुनः इदम् एकं दुःखम् अस्ति। आनन्दस्य आविर्भावः भवति, अनुभूतिः भवति चेत् पुनः प्रतिपादने अपि काचित् एका शक्तिः अपेक्षिता वर्तते। अतः अत्र सुखम् इत्यस्य एकस्य विशेषणस्य तादृशः अर्थः अस्ति, अनुभूतस्य आनन्दस्य प्रतिपादनं कर्तुं शक्यते, येन जनेन ब्रह्मतत्त्वम् अनुभूतम्। ब्रह्मतत्त्वस्य आनन्दः लब्धः, किन्तु तस्य लब्धस्य आनन्दस्य यदि सः प्रतिपादनं कर्तुं शक्नोति, वर्णयितुं शक्नोति चेत् इदमपि एकं सुखमस्ति। अतः आनन्दस्याभिव्यक्तिः सुखम् इति अत्र कथनस्य बीजं, तात्पर्यम्। आनन्दस्यानुभूतिः तस्य अभिव्यक्तिः, आनन्दस्यानुभूतेरभिव्यक्तिः सुखम्, एतादृशं वक्तुं शक्यते। तादृशस्य सुखस्य भावः यत् सुखं सर्वैः न लभ्यते, तादृशम् इदं सुखम् अस्ति। कीदृशं तत् सुखं? तर्हि प्राप्तस्य आनन्दस्य प्रतिपादनं, प्रतिपादने अपि सुखम्। कश्चित् जनः आनन्दम् अनुभवति, किन्तु मया आनन्दः अनुभूतः इति यदि वर्णयितुं न शक्नोति, प्रतिपादयितुं न शक्नोति, बोधयितुं ज्ञापयितुं न शक्नोति चेत् पुनः तदेकं दुःखम्। किन्तु यदि तादृशः अवसरः लभ्यते चेत् सुखम्। एवं प्रकारेण अत्र आनन्दरसस्य प्रकाशः, आनन्दरसस्य प्रकाशनं येन भवति तत् सुखम्। अत्र सुखशब्दस्य तादृशः अर्थः कृतः अस्ति। आनन्दस्य प्रकाशनं भवति चेत् सुखम्। एवमेव कदाचित् आनन्दः भवति चेत् परमात्मनः विभोः अनुकम्पा, किन्तु आनन्दस्यानुभूत्यै अपि
कश्चिदेकः अवसरः आवश्यकः। मनुष्यः एतेषु दिवसेषु आनन्दम् अनुभवति। नवरात्र महोत्सवः चलति, तर्हि एतस्मिन् उत्सवे रात्रौ ये केचन भक्ताः भवन्ति, ते भक्ताः रासक्रीडां कृत्वा आनन्दम् अनुभवन्ति। प्राप्तस्य आनन्दस्य यदि पुनः कुत्रचित् सत्पात्रे वर्णनं कर्तुम् अवसरं प्राप्नोति, यदस्माभिः कीदृशः आनन्दः अनुभूतः तद् वर्णनं कर्तुं यदि अवसरं प्राप्नोति चेत् तत् सुखम्। अत्र सुखशब्दस्य तादृशः अर्थः कृतः अस्ति। ब्रह्मतत्त्वं कीदृशमस्ति? ब्रह्मतत्त्वम् आदौ अस्माभिः ज्ञातं निरन्तरानन्दरसस्वरूपम् अस्ति, आनन्दरसस्वरूपम् अस्ति। किन्तु आनन्दरसस्वरूपस्यापि अभिव्यक्तिः भवति चेत् तत् पुनः सुखम् अस्ति। कर्णौ स्तः किन्तु यदि श्रोतुं शक्तिः नास्ति चेत् दुःखम्। कर्णः अस्ति इति आनन्दस्य विषयः, किन्तु श्रोतुं शक्तिः अपि अस्ति इति सुखस्य विषयः। तद्वत् अतः एकं विशेषणम् अस्ति सुखम्। इदं तत्त्वं सुखात्मकम् अस्ति, यस्य अभिव्यक्तिं कर्तुमपि शक्यते इति। अग्रिमं विशेषणम् अस्ति निष्कलम्। निष्कलम् इति एकं विशेषणम्। कलारहितं निष्कलम्। इदमित्थम् एव अस्ति इति वक्तुं न शक्यते। निष्कलम्। का कला अस्ति? का कला अस्ति? सर्वाः अपि कलाः सन्ति, तथापि सः निष्कलः अस्ति, तथापि तत् निष्कलम् अस्ति, कलारहितम् अस्ति, अबाधितम् अस्ति, अपरिच्छिन्नम् अस्ति, सर्वव्यापकम् अस्ति, एकमेवाद्वितीयम् अस्ति। तत्र कस्यापि भागस्य खण्डनं नास्ति, अखण्डितम् अस्ति, अर्थात् निष्कलम् अस्ति, अखण्डितम् अस्ति, अखण्डितम्, खण्डरहितम् अखण्डितम् इति एतादृशम् इदम् एकं तत्त्वम् अस्ति। विविध प्रकारैः खण्डान् कृत्वा दर्शयितुं प्रतिपादयितुं न शक्यते। कदाचित् प्रतिपादयितुं शक्यते, तथापि स च खण्डितः न भवति, तच्च ब्रह्मतत्त्वं खण्डितं न भवति, मण्डितम् एव भवति। परन्तु कश्चित् एकः भागः एव ज्ञातः अस्माभिः परब्रह्मणः, तेन एकेन भागेनैव यः ज्ञातः तावान् एव ईश्वरः अस्ति इति न, तथापि अखण्डितं रूपं तु तस्य अस्त्येव इति कृत्वा अत्र निष्कलम् इति एकं विशेषणं प्रदत्तं वर्तते। खण्डरहितं, खण्डरहितं, अखण्डितं, कलारहितम्। अत्र कलारहितं नाम कला एव नास्ति इति न, अपि तु सर्वासामपि कलानां समाहारः अस्ति। काचिदेका कला अस्माभिः अनुभूयते, किन्तु तस्य अर्थः तादृशः न भवति यद् इयम् एका एव कला अस्ति। इयम् एका कला मया ज्ञाता, अन्याः अपि बह्व्यः कलाः सन्ति। अतः निष्कलम्। अग्रिमं विशेषणं महत्वपूर्णम्, अप्रमेयम्। परब्रह्म तत्त्वं कीदृशमस्ति? तर्हि उक्तम् अत्र अप्रमेयम्। परिमाणं कर्तुं न शक्यते, तादृशम् अनुपमम्, उपमां दातुं न शक्यते। भवतु ईश्वराय उपमा दत्ता वर्तते, ब्रह्मणे उपमा न प्रदत्ता अस्ति। इदं ब्रह्मतत्त्वं कीदृशमस्ति इति न, किन्तु ईश्वरः कीदृशः अस्ति तस्य उपमा प्रदत्ता वर्तते। श्रीमद्भागवत महापुराणे 2. स्कन्धे 9. अध्याये इदमागच्छति, यत्र स्वयं भगवान् नारायणः कृपां कृत्वा ब्रह्मणे स्वधाम दर्शनं कारयति। तद्धाम दर्शनं कृत्वा ब्रह्मा वदति। एवं च तत्र उक्तम् अस्ति, परब्रह्मणः परमात्मनः भगवतः ईश्वरस्य पुराणपुरुषोत्तमस्य गणना कृता वर्तते। उपमा तत्र प्रदत्ता अस्ति, यथा ऊर्णनाभिः, ऊर्णनाभिः
ऊर्णनाभिः एकस्मिन् कोणे भवनं निर्माति तत्रैव निवसति। पुनश्च ऊर्णनाभिः तत्र स्थातुं न इच्छति, अन्यत्र गत्वा स्थातुम् इच्छति चेत् पुनः तद्गृहं पुनः सम्पूर्णतया संकीर्णं कृत्वा स्वनाभ्यां स्वनाभौ वा स्थापयित्वा पुनः एकस्मिन् कोणे गत्वा तत्र प्रसारयति। ईश्वरः अपि तादृशः अस्ति। सम्पूर्णस्य जगतः, सम्पूर्णस्य विश्वस्य, सम्पूर्णस्य ब्रह्माण्डस्य निर्माणं कृत्वा तत्र निवसति। पश्चादिच्छति इदानीम् एतत् पुरातनं जातं, कालः समाप्तः, पुनः प्रलयं कृत्वा स्वस्मिन् स्थापयति, पुनः अग्रे कालक्रमेण पुनः तस्य जगतः विस्तारं करोति। यथा ऊर्णनाभिः। श्रीमद्भागवत महापुराणे वारचतुष्टयम् अयं प्रसंगः आगच्छति। 11 स्कन्धे अपि आगच्छति, यत्र ईश्वराय यदि कस्यचित् उपमा दीयते चेत् ऊर्णनाभेः एव उपमां दातुं शक्यते। किन्तु अत्र तु अप्रमेयम् इति उक्तम्, अर्थात् अनुपमम्। ब्रह्मतत्त्वं तादृशम् अस्ति। ब्रह्मतत्त्वाय उपमां दातुं न शक्यते, तादृशम् इदं तत्त्वं वर्तते। अनुमानेन, उपमानेन, अर्थात् विविधैः प्रमाणैः प्रमाणितं कर्तुं न शक्यते इति अप्रमेयम्। मापनं कर्तुं न शक्यते, अतः परिमाणम् इति अस्माभिः उक्तं। मापनं कर्तुं न शक्यते यत् एतावदस्ति इति। कश्चित् पृच्छति भवतां दीर्घत्वं कियदस्ति, तर्हि तद् मापनं कृत्वा वक्तुं शक्यते। यद् मम लम्बायमाना स्थितिः एतावती अस्ति इति वक्तुं शक्यते। अस्माकं व्यासः कीदृशः तद् वक्तुं शक्यते। किन्तु परब्रह्मणः व्यासविषये कियती स्थितिः अस्ति, मापनं कियदस्ति, उन्नतता कीदृशी अस्ति, कियती च अस्ति, एतत् सर्वं परिगणयितुं न शक्यते। अतः अत्र उक्तम् अप्रमेयम्। उपमानादि प्रमाणैः अनुमानेन एवं प्रकारेणापि ज्ञातुं न शक्यते। तादृशम् इदम् एकम् अद्वितीयं तत्त्वमस्ति, अनन्ततत्त्वमस्ति, सत्यं तत्त्वमस्ति। अतः तुलनां कर्तुं न शक्यते इति कृत्वा अतुलनीयम् अस्ति। एतदर्थम् अत्र कश्चित् विलक्षणः शब्दः प्रदत्तः अस्ति। यः शब्दः अस्ति अप्रमेयम्। प्रमा शब्दः अस्ति। प्रमा शब्दस्य अर्थः भवति शुद्धं ज्ञानम् इति प्रमा, किन्तु अप्रमेयम्। परब्रह्मणः विषये इदमित्थम् एव अस्ति इति वक्तुं न शक्यते। यैः ईश्वरः अनुभूतः, यैः ईश्वरः ज्ञातः, तैः ईश्वरः वर्णितः, किन्तु एवं प्रकारेण एव अस्ति इति धिया न वर्णितः। मया एतादृशः अनुभूतः, मम दृष्ट्या अयम् एतादृशः अस्ति। कारणं गजेन्द्रोऽपि वर्णयति 8 स्कन्धे भागवते, प्रह्लादोऽपि वर्णयति 7 स्कन्धे भागवते, ध्रुवोऽपि वर्णयति 4 स्कन्धे भागवते, पृथुवपि वर्णयति 4 स्कन्धे भागवते, जडभरतोऽपि वर्णयति 5 स्कन्धे भागवते, अजामिलोऽपि वर्णयति 6 स्कन्धे भागवते, अम्बरीशोऽपि वर्णयति 9 स्कन्धे भागवते, गोप्यः अपि वर्णयन्ति 10 स्कन्धे भागवते, नवयोगीश्वराः अपि वर्णयन्ति 11 स्कन्धे भागवते, कपिलोऽपि वर्णयति देवहूत्याः अग्रे 3 स्कन्धे, तत्र उद्धवोऽपि वर्णयति विदुरस्याग्रे 3 स्कन्धे। एवं प्रकारेण श्री शुकदेवेनापि वर्णितः परीक्षितः अग्रे। किन्तु सर्वैः मया एतादृशः अनुभवः कृतः, मम अनुभूतिः एतादृशी अस्ति, मम दृष्ट्या ईश्वरः एतादृशः अस्ति। एवं प्रकारेण ईश्वरः वर्णितः। इदम् इत्थम् एव अस्ति, मया यः अनुभवः कृतः, मया यादृशः ज्ञातः तादृशः एव अस्ति, विविधः अन्यः कश्चित् प्रकारः नास्ति इति न उक्तम्। मया या अनुभूतिः कृता सा अनुभूतिः एतादृशी वर्तते। श्रीविष्णो श्रवणे परीक्षिदभवत्, वैयासकिः कीर्तने प्रह्लादस्मरणे, तदङ्घ्रिभजने लक्ष्मी पृथुः पूजने, अक्रूरस्त्वभिवन्दने कपिपतिः दास्येऽथ सख्यर्जुनः,
सर्वस्वात्मनिवेदने बलिरभूत् त्रैलोक्यनाथो हरिः कृष्णाप्तिरेषां फलम्। तर्हि श्रवणभक्त्या ईश्वरः कीदृशः इति परीक्षिता अनुभवः कृतः। कीर्तनभक्त्या ईश्वरः कीदृशः इति श्रीशुकदेवेन प्रकटितः। स्मरणभक्त्या ईश्वरः कीदृशः इति प्रह्लादेन ज्ञापितः। सख्यभक्त्या ईश्वरः कीदृशः इति अर्जुनेन बोधितः। दास्यभक्त्या ईश्वरः कीदृशः इति हनुमता प्रतिपादितम्। सर्वस्वनिवेदने आत्मनिवेदनं कृत्वा ईश्वरस्यानुभूतिः भवति। स च ईश्वरः कीदृशः इति बलिना प्रतिपादितः। वन्दनं कृत्वा उक्तं यदीश्वरः कीदृशः इति अक्रूरेण तत् प्रतिपादितं प्रोक्तम्। एवं प्रकारेण विविधाभिः भक्त्याभिः तर्हि भक्तिभिः विविधाभिः भक्तिभिः ईश्वरः कीदृशः इति विविधैः भक्तैः तत्र प्रतिपादितं वर्तते। देवर्षि नारदेनापि उक्तं मया अयम् एतादृशः अनुभूतः वर्तते, ईश्वरः एतादृशः अस्ति। एवं प्रकारेण अनुभूतिः सर्वैः कृता अस्ति, किन्तु तथापि इदमित्थम् एव अस्ति इति वक्तुं न शक्यते इति कृत्वा परब्रह्मणः एकं विशेषणमस्ति अप्रमेयम्। शुद्धेन ज्ञानेनापि पूर्णतया वर्णयितुं न शक्यते। मया यावती अनुभूतिः कृता तावती एव अत्र उपस्थितिः कारिता कृता च इति कृत्वा अप्रमेयम्। तदनन्तरं परमात्मनः परब्रह्मणः एकं विशेषणमस्ति अरूपम्। तस्य एकं रूपं निश्चितं नास्ति। बहूनि सन्ति रूपाणि, बहूनि सन्ति नामानि, रूपाणि च सुतस्य ते गुणकर्मानुरूपाणि तान्यहं वेद नो जना इति गर्गाचार्यः श्रीमद्भागवत महापुराणे दशमस्कन्धे पूर्वार्धे भगवतः नामकरण संस्कार विधौ कथयति। बहूनि रूपाणि सन्ति, एकमेव रूपं तस्य नास्ति। स्वरूपम् एकमेव भवति, रूपं भिन्नं भिन्नं भवति। अतः भगवान् कृष्णः भिन्नः, दामोदरः भिन्नः, अच्युतः भिन्नः, गोविन्दः भिन्नः, गोपालः भिन्नः। एवं प्रकारेण भगवतः सहस्रशः नामानि सन्ति। तेषु सर्वेषु नामस्तु परमात्मनः स्वरूपम् एकमेव, किन्तु रूपं भिन्नं भिन्नं। लीला भिन्ना भिन्ना अस्ति इति कृत्वा नाम भिन्नं भिन्नम् अस्ति इति कृत्वा अत्र उक्तम् अरूपं, रूपरहितं, नित्यम् अपरिच्छिन्नम् एकं रूपं तस्य नास्ति। प्रतिक्षणं तत्र परिवर्तनं दृश्यते तस्य रूपे। कदाचित् विश्वरूपदर्शनं कारयति, कदाचित् विभूति योगेन सह कुत्र कुत्र अस्ति तत् प्रतिपादयति, कदाचित् मयि किं किम् अस्ति तत् प्रतिपादयति, कदाचित् गीतां श्रावयति, कदाचित् वेणुं श्रावयति, मुरलीं श्रावयति, कदाचित् गीतां श्रावयति, कदाचित् कालीय नागे लीलां करोति चेत् कदाचित् गोवर्धन लीलां करोति, कदाचित् नवनीत भक्षणं करोति, कदाचित् नृत्यति, कदाचित् मथुरां गत्वा कंसं मारयति, कदाचित् द्रौपद्याः रक्षणं करोति, कदाचित् दुर्योधनाय अपि उपदिशति यद् युद्धं मास्तु, कदाचित् भीष्मः प्रार्थयति चेत् पुनः तत्र समुपस्थितः भवति, कुटिलकुन्तलैः तत्र उपस्थितः भवति, कदाचित् रथस्य चक्रं गृहीत्वा भीष्मे प्रहरति। विविधानि रूपाणि सन्ति, स्वरूपम् एकमेव अस्ति, किन्तु रूपं भिन्नं भिन्नं वर्तते। रूपं रूपं प्रतिरूपो बभूव, एतादृशमपि एकं वचनम् उपनिषत्सु आगच्छति। रूपं रूपं प्रतिरूपं बभूव, विविधानि रूपाणि धृतानि, तस्य कश्चित् एकः निश्चितः आकारः नास्ति, विविधाः आकाराः सन्ति इति कृत्वा सः निराकारः अस्ति। अत्र विशेषणं तदस्ति परब्रह्मणः यत् अरूपम्। रूपं नास्ति इति न, किन्तु एकं रूपं निश्चितं नास्ति इति कृत्वा अरूपम्। अन्यथा अरूपम् इत्यस्य अस्माभिः अर्थः कः क्रियते, कीदृशः अर्थः भवति? न रूपम् इति अरूपम्। यथा जलम्, जलस्य रूपं कीदृशं, जलस्य आकारः कीदृशः? यदि चषके जलम् अस्ति चेत् चषकस्य आकारः यादृशः अस्ति तादृशः आकारः जलस्य। यदि कुम्भः अस्ति चेत् कुम्भे जलम् अस्ति चेत् कुम्भस्य यादृशः आकारः तादृशः आकारः जलस्य। तद्वत् नदी अस्ति चेत् नद्याः यादृशः आकारः तादृशः आकारः जलस्य। यदि समुद्रः अस्ति चेत् समुद्रस्य यादृशः आकारः चेत् तादृशः आकारः जलस्य। तत्र अस्माकं शीतयन्त्रं भवति गृहे,
तत्र तुषारं कर्तुं जलं तत्र कस्मिंश्चित् एकस्मिन् पात्रे स्थाप्यते, पश्चात् जलात् पुनः तत् तुषाररूपं गृह्णाति चेत् तस्मिन् समये तादृशः आकारः। आचमनं क्रियते चेत् पञ्चपात्रात् जलं स्वीकृत्य अस्माभिः करतले जलं स्वीक्रियते चेत् पुनः तत्र जलस्य तादृशः आकारः। भगवान् शङ्करः स्वजटायां गङ्गां धारयति चेत् तस्मिन् समये जलस्य तादृशः आकारः। ब्रह्मणा कमण्डलौ तत् जलं धृतमस्ति चेत् कमण्डलोः यादृशः आकारः तादृशः आकारः पुनः तस्य जलस्य। एवं प्रकारेण एकं रूपं निश्चितं नास्ति, विविधानि रूपाणि सन्ति, बहूनि रूपाणि सन्ति, बहूनि नामानि सन्ति, बह्व्यः लीलाः सन्ति इति कृत्वा अत्र परब्रह्मणः एकं विशेषणं प्रदत्तमस्ति, अरूपम्। एकं रूपं निश्चितं नास्ति, पुनः एकः आकारः निश्चितः नास्ति। बाल्यावस्थायां भवतु अस्माकमपि षड्भावविकाराः अस्मासु सन्ति। अस्ति, जायते, विपरिणमते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यति इति षड्भावविकाराः। किन्तु षड्भावविकारेषु अस्माकं स्थितिः तत्र पूर्णतया आगच्छति। एते षड्भावविकाराः अस्माभिः स्मर्तव्याः। अस्माकं रूपं निश्चितमस्ति, किन्तु एतेषु षड्भावविकारेषु निहितमस्ति। परमात्मनः तादृशं नास्ति, परब्रह्मणः तादृशं नास्ति। अस्माकं ये षड्भावविकाराः सन्ति तत्र किम् अस्ति? मातुः गर्भे अस्माकं स्थितिः अस्ति इति प्रथमः भावविकारः अस्ति। पश्चात् गर्भात् जन्म भवति इति कृत्वा जायते, पश्चात् शनैः शनैः वृद्धिं गच्छति इति कृत्वा वर्धते, पश्चात् तत्र क्रमेण परिवर्तनम् आगच्छति, विपरिणमते, पश्चात् अग्रे गत्वा पुनः तत्र क्षयः भवति शनैः शनैः, केशानां, दन्तानां, नेत्रयोः शक्त्याः, चरणयोः शक्त्याः, एवं प्रकारेण क्षयः भवति इति कृत्वा अपक्षीयते, पश्चात् विनश्यति, अन्ततो गत्वा नाशः भवति, मृत्युः भवति। एवं प्रकारेण षड्भावविकारेषु अस्माकं रूपं निर्धारितमस्ति, निश्चितमस्ति, यद् एतदेव भविष्यति। किन्तु परमात्मनः तथा नास्ति। सः कदाचित् वामनोऽपि भवति, कदाचित् विराट् अपि भवति। अस्माकं स्थितिः तादृशीरस्ति, यद् बाल्यावस्थायां वामनस्थितिः, पश्चात् शनैः शनैः वयं विराट् स्थितिं प्राप्नुमः, पुनः विराट् स्थितेः वामनात्मिका स्थितिः न भवति। अतः इयम् एका मर्यादा वर्तते अस्माकं। परब्रह्मणः इयं मर्यादा नास्ति। सः वामनोऽपि अस्ति, विराटोऽपि अस्ति। वामनात् विराटत्वम् एवं च विराटात् वामनत्वम्। अस्माकं स्थितिः तादृशी नास्ति। अतः अत्र उक्तम् अरूपम्, आकारः कश्चिदेकः निश्चितः नास्ति इति कृत्वा निराकारस्वरूपमपि ईश्वरस्य अस्ति, जीवात्मनः नास्ति, परमात्मनः अस्ति। अग्रे विशेषणं दत्तमस्ति अव्यक्तम्। अव्यक्तम् पूर्णतया प्रकटितं ब्रह्मतत्त्वं नास्ति। श्रीमद्भगवद्गीतायाम् 8मे अध्याये किं तद् ब्रह्म किमध्यात्मम् एवं प्रकारेण तत्र प्रश्नाः पृष्टाः सन्ति। तत्र एकः प्रश्नः अस्ति, किं तद् ब्रह्म, ब्रह्मतत्त्वं किं, कीदृशम् इदं ब्रह्मतत्त्वं? तर्हि अत्र उक्तमस्ति अव्यक्तम्। ज्ञानेन्द्रियैः, कर्मेन्द्रियैः, पञ्चप्राणैः, पञ्चमहाभूतैः, अन्तःकरणचतुष्टयेनापि एतस्य पूर्णतया बोधः न भवति, तादृशम् इदं तत्त्वमस्ति इति कृत्वा अव्यक्तम्। व्यक्तं भवति, किन्तु व्यक्तस्वरूपे एव अस्ति इति न। ईश्वरः आसीत्, किन्तु मथुरायां प्रकटितः, पुनश्च गोकुलं गतः, वृन्दावने स्थितः, पुनः द्वारिकां प्राप्य प्रभासतीर्थं प्राप्य स्वधाम गमनं विहितम् इदम् एकं तत्त्वम् आगतं गतं च। तद् व्यक्तं भवति, अव्यक्तं भवति, किन्तु तस्य मूला स्थितिः अस्ति अव्यक्तात्मिका स्थितिः, अव्यक्तम् अस्ति। काचित् प्रक्रिया भवति चेत् व्यक्तं भवति। यथा दुग्धम् अस्ति, किन्तु काचित् प्रक्रिया भवति चेत् तस्मात् एव दुग्धात् घृतं भवति। तद्वद् ईश्वरः अस्ति, किन्तु भक्त्याः काचित् प्रक्रिया भवति चेत् प्रकटितः भवति। यथा प्रह्लादाय स्तम्भात् प्रकटितः, तर्हि तस्मिन् समये अस्माभिः अव्यक्तम् इति रूपं वक्तुं न शक्यते, व्यक्तरूपम् अस्ति। किन्तु व्यक्तरूपं दीर्घकालीनं नास्ति,
अधिककालं यावत् तु परमात्मा अव्यक्तस्वरूपे एव अस्ति। रामरूपेण आगतः किन्तु कालः निर्धारितः अस्ति। तावान् कालः एव स्थितः, पश्चात् गतः। द्वापरे पुनः कृष्णस्य रूपं धृत्वा आगतः किन्तु निर्धारितः कालः पुनः गतः। वर्तमानकाले एकेनापि अवतारेण सह न स्थितः। तस्य पूर्णरूपेण स्थितिः नास्ति, अस्ति किन्तु अव्यक्तात्मिका स्थितिः अस्ति। प्रकटितं रूपं नास्ति, अप्रकटितं ब्रह्मरूपम् इति अव्यक्तम्। प्रकटितं न भवति। ज्ञानेन्द्रियैः कर्मेन्द्रियैः अनुभवं कर्तुं न शक्यते, बुद्ध्या अनुभवं कर्तुं न शक्यते। मनसा वाङ्मनसातीतं, वाङ्मनसातीतं, वाण्या मनसा यत् अतीतं स्वरूपम् अस्ति, अव्यक्तं स्वरूपम् अस्ति, यस्य वर्णनं कर्तुं न शक्यते। अगोचरत्वं, तत्र एकः शब्दः अस्ति अगोचरत्वं। गोचरैः इन्द्रियैः ज्ञातुं न शक्यते इति अगोचरः। गोचर शब्दस्य कः अर्थः भवति? इन्द्रियं वा इन्द्रियाणि। गो शब्दस्य एकः अर्थः अस्ति इन्द्रियाणि। तर्हि गवाम् इन्द्रियाणां चर समूहः इति गोचर। किन्तु अयम् ईश्वरः वा इदं ब्रह्मतत्त्वम् अगोचरम् अस्ति, इन्द्रियैः ज्ञातुं न शक्यते, न गोचरैः ज्ञातुं शक्यते इति अगोचरम्। अत्र उक्तमस्ति अव्यक्तम्। शब्दान्तरेणैव उक्तमस्ति किन्तु अत्र उक्तम् अव्यक्तम्। तदनन्तरं विशेषणमस्ति अनाख्यम्। आख्यम् इत्यस्य अर्थः भवति नाम। अत्र उक्तम् अनाख्यम् अर्थात् नामरहितम्। तस्य एकमेव नाम नास्ति। एका लीला एकं नाम, द्वितीया लीला द्वितीयं नाम, तृतीया लीला तृतीयं नाम। तर्हि यावत्यः लीलाः कृताः तावत् तावन्ति नामानि सन्ति, किन्तु याः लीलाः न कृताः तानि अपि नामानि सन्ति, किन्तु तानि नामानि वयं न जानीमः। गर्गाचार्यः कथयति अहं तानि सर्वाण्यपि नामानि जानामि, भवन्तः न जानन्ति। तत्र नन्दबाबा अस्ति, यशोदा अस्ति, गोशाला अस्ति। तत्र उषित्वा तत्र स्थित्वा यदा नामकरण संस्कार विधि चलति तस्मिन् समये गर्गः वदति, गर्गाचार्यः वदति बहुनी सन्ति नामानि रूपाणि च सुतस्य ते गुणकर्मानुरूपाणि तानि अहं वेद न जनाः, तान्यहं वेद नो जनाः। अहं वेद किन्तु जनाः न वेद, जनाः न जानन्ति, अहं जानामि। बहुनि नामानि सन्ति, बहुनि रूपाणि सन्ति, किन्तु सर्वाणि नामानि सर्वाणि रूपाणि सर्वे न जानन्ति, किन्तु सर्वाणि नामानि सर्वाणि रूपाणि अहं जानामि इति गर्गाचार्यः वदति। अतः अत्र उक्तम् अनाख्यम्। एकम् एव नाम नास्ति, एवं च तस्य नाम्नः यः अर्थः भवति तस्मिन् अर्थे एव सीमितः नास्ति। एतादृशः अयम् ईश्वरः अस्ति, अर्थात् रूपाकाररहितः, रूपरहितः आकाररहितः इति कृत्वा अनाख्यम्। यस्य वस्तुनः रूपम् अस्ति, यस्य वस्तुनः आकारः अस्ति, तस्यैव वस्तुनः नाम अस्ति। यदि रूपं नास्ति, यदि आकारः नास्ति चेत् नाम अपि नास्ति। तद्वत् इति कृत्वा अनाख्यम्। इदं ब्रह्मतत्त्वं तादृशमस्ति यद् ब्रह्मतत्त्वमस्ति अनाख्यम्। परमात्मनः परब्रह्मणः निर्देशनं कर्तुम् इदमित्थमेवास्ति। तस्य रूपं कीदृशं, तस्य गुणः वा गुणाः कीदृशाः, तद् व्यावर्तयितुम् अन्येभ्यः पदार्थेभ्यः अयं भिन्नः अस्ति इति अस्माभिः यदा प्रतिपादनीयं भवति तस्मिन् समये कदाचित् अस्माकं पार्श्वे किमपि नाम न भवति। किं वक्तव्यम् एतस्मै अहं न जानामि, एतस्मै किं कथनीयम् अहं न जानामि, इदं किं स्वरूपं न जानामि। यथा भगवान् श्रीकृष्णः श्रीमद्भागवत महापुराणे दशमस्कन्धे एकां लीलां करोति। सा लीला का वर्तते? अग्निपानलीला। अग्निपानलीला, अग्निं पिबति, दावानलपानम्। तर्हि तस्मिन् समये तद् रूपं तत् स्वरूपं तां स्थितिं दृष्ट्वा दर्शकाः विचारयन्ति, भक्ताः विचारयन्ति, इदानीम् एतस्मै किं नाम देयं,
किम करोति अयम न अवगम्यते न जानीमः का लीलायम अस्यै लीलायै किम कथनीयम् एतस्य किम तात्पर्यम् अवगन्तुं न शक्यते अतः अनाख्यम् अत्र नामकरणं कर्तुं न शक्यते। एवं च अन्तिमं विशेषणं वर्तते ज्योतिः स्वयं स्वयं ज्योतिः अस्ति अर्थात् तस्य यः प्रभावः अस्ति तस्य यः प्रकाशः अस्ति सः स्वस्यैव वर्तते कस्मात् कस्मैचित् स्वीकृतः इति न कस्मात् स्वीकृतः कस्मादपि न स्वस्यैव प्रकाशः अस्ति मद्भयाद् वाति वातोऽयं सूर्यस्तपति मद्भयात् वर्षतीन्द्रो दहत्यग्निः मृत्युश्चरति मद्भयात् सूर्यः न कथयति यद् अयं प्रकाशः मम एव वर्तते अयं प्रकाशः केनचित् प्रदत्तः अस्ति मम स्वस्य प्रकाशः नास्ति तद्वत् चन्द्रमाः अपि न कथयति मयि या शीतलता वर्तते सा शीतलता मम एव अस्ति केनचित् प्रदत्ता अस्ति ईश्वरः कथयति सूर्याय प्रकाशः मया दत्तः चन्द्रमसे शीतलता मया प्रदत्ता समुद्राय जलं मया प्रदत्तम् एवं प्रकारेण यमः कथयति मम या शक्तिः अस्ति सा शक्तिः मम एव अस्ति इति न केनचित् प्रदत्ता वर्तते किन्तु ईश्वरः कथयति मयि यदस्ति तद् मम एव अस्ति मया अन्यत्र अन्यस्मात् स्थानात् एतत् स्वीकृतं नास्ति इति अतः स्वयं ज्योतिः एवं प्रकारेण विविधानि विशेषणानि परमात्मनः परब्रह्मणः प्रतिपादितानि सन्ति कालावधिः अत्र सञ्जातः इति कृत्वा द्वाभ्यां श्लोकाभ्यां सत्रमिदं पुनरेकवारं विभोः चरणयोः समर्प्य अस्माभिः पूर्णं क्रियते धर्मस्य विजयो भूयाद् धर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 ओम।